ओंजातवेदे सुन से सोम मराती यथो निदहाति वेद सन पर्षति तो दुर्गा विश्वा नवे वसुंधु दुरीतावर्ना तपसा ज्वलती वैरोचनी कर्ण फलेशुष्टा दुर्गा देवी शरणमहम प्रपद्ये सुदरसी तरसे अग्ने त्वम् पारयानव्यो अस्मान्स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलानुग्वीभवात्कायतनयायसंयोः विश्वारिणो विश्वार दुर्गहा जातवेदः सिन्धुन्न दुरितातिपर्षि अग्ने अत्रिवन्मनसा गुणानास्माकम् बोध्यपितनूनाम् पृतनादितकम् सहमानमग्रमद्यघुम् हुवेमपरमात्सधस्तातु सनः परुषदि दुर्गाणि विस्वाक्षामद्यो अतिदुरितात्यग्निः प्रत्नो शिकमेत्योऽध्वरेषु सनाच्च होता सत्सि नभ्यश्च सत्सी स्वाञ्चाज्ञप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुज्योनिषिक्कं तवेन्द्रविष्णु रणसञ्चरेमा नाकस्य पृष्ठमभिशंवसानो वैष्णवी लोक इहमादयन्तां कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् श्रीमहाकालीमहालक्ष्मीमहासरस्वतीस्वरूभ्य श्रीअन्नपूर्णास्वरूपा श्रीसर्वमङ्गलादेव्ये नमो नमः प्रार्थनमस्कारान् समर्पयामि